ॐ अदज्ञानम् ॐ पादाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीम् अम्बा त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोस्तुते व्यास विशालबुद्धे उल्लारविन्दाय तपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रेकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सुदेवसुतं देवं कंसचाणूर्यमर्दनं देवकीनकपरमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोण तथा जयद्रज्जला गान्धारवीलोत्पला शल्यग्राहवती कृपेण महनि कर्णेन वेलाकुला अद्वैत विकर्ण गोलमकरा दुर्योधनवर्तिनीं सोतीर्न खलु पाण्डवैरननदि कैवत्तक केशवः पाराशर्यवत् सरोजममलं गीताद्गन्धोत्कटं नानाख्यानकेसरं हरिकदा सम्बोधनबोधितुं लोके सज्जनसत्पदैः अहरहः प्रेप्यमानं मुदा भूयात् भारतपङ्कजं कलिमला प्रध्वंसिनः श्रेयसे मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृच्छानगन्धं वन्दे विष्णुं भवभयहरं योगिहृच्छानकन्यम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुहा स्तुवन्ति दिव्यैः स्तैः वेदैः साङ्गपद क्रमोपनिषदैः गायन्ति यं सामगाः ज्ञानावस्थिता तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यां तं न विदुः सुरासुरगणा देवाय तस्मै नमः।